एकदा दधिविमाधकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन्नङ्कमेत्य पपिवान् पयोधरौ अर्धपीतकुचकुड्मळे त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गता क्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्ददेवदधिभाजनं त्वया उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्शसा सद्य एव दधिविस्तृतं शितौ वेदमार्गपरिमार्गितं मृष त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलूखले दीयमाननवनीतमोतवे त्वां प्रगृह्य बत भीतिभावना भासुराननसरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रचनामुपादते बन्धुमिच्छदियमेव सज्जन तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहून् द्वङ्गुलोनमखिलं किलैक्षत विस्मितोऽस्मितसखी जनेक्षितम् स्विन्नसन्नवपुषं निरीक्ष्यताम् नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः स्थीयतां चिरमुलूखले खले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्।